पाशो नित्यं गिरुरूनवा सहस्रास्तो विजय व्यवसायो हा निंदता अर्थ धर्माणां पाणां यज्ञ कामनाथना दक्ष या यागा पारीचा सो मध्यस्थ मत्ता तेजोपाली बलहा मुदो दीर्घो दीर्घो गंभीर घोषो गंभीरो गंभीर बलवाना नन्य क्रोध रूपो नन्य क्रोधो वृक्ष कणादि विभो सुदीक्षणा दर्शनस्य महाकायो महामना विश्वक्षीरो हरियज्ञ संयोग पीडवाना दीक्षात हर्षस्य सहस्र कर्म कलापिता विष्णु प्रसादितो यज्ञो समित्रो वाट वामुका हुतासनस्यास्य प्रशांतात्मना हुताननाम उग्र तेजा महातेजा जनयो विजय कालकिम ज्योतिषामयनं सिद्धं सर्वविग्रह एव च शिखी मुंडी जटी ज्वाली मूर्तिजो मृदंगो बलिया वैष्णवी षण्वी ताली खलिय काल कंटकटः नक्षत्र विग्रह मति गुण गुण बुद्धिर्योगमः प्रजापति विश्वबाहु विभागा सर्व गोमुखा विमोचना सुशरणो हिरण्य कवचोद्भवः मेढोचो बलचारी च महीचारी स्तोत्रस्तथा सर्वतुर्य निदानादि च सर्वतोय परिग्रह ज्ञान रूपो गुहावासी गुहोमाली तरंगभितः त्रिदशः त्रिनेत्रः कालकृतः कर्म सर्वबंध विमोचनः बंधनाथ सुरेन्द्राणां सुधिसत्व विनाशनः सांख्य प्रसादो दुर्वासः सर्वसाधु निषेधितः प्रसन्न कंदो विभागस्यो तुल्यो यज्ञ विभागितं सर्ववासः सर्वचारी दुर्वासा वासुरोम्बरः हेमो हेम करो यज्ञ सर्वधारी धरोत्मना लोहिताक्षो महाक्षरस्य विजयाक्षो विशारदः संग्रहो विग्रह कर्तो सर्वचिरा निवासिनम मुख्य मुख्य त्रिनेत्रम शंकर अस्ति कलाहि सर्वकामदः सर्वकाल प्रदासस्य सुबलो बाल रूप दृढः सर्वकाम वरास्यो सर्वदा सर्वतो मुगा आकाश निर्माण पसस्य निपाति कजः रौद्र रूप यो सुरादित्यो बहुरश्मि सुवर्चसी वस्तु वेगो महावेगो मनोवेगो निशाचरः सर्ववासी त्रियावासी उपदेश करोर करः।